Vishnu Sahasranamam word form. Om शुक्लांबरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्न उपशान्तये। ॐ विश्वं विश्वं विष्णुः विष्णुः वषट्कारः वषट्कारः भूतभव्य भवत्प्रभुः भूतभव्य भवत्प्रभुः भूतकृत् भूतकृत् भूतभृत् भूतभृत् भावः भावः भूतात्मा भूतात्मा भूतभावनः भूतभावनः भूतात्मा भूतात्मा परमात्मा च मुक्तानां परमागतिः अव्ययः अव्ययः पुरुषः पुरुषः साक्षी साक्षी क्षेत्रज्ञः क्षेत्रज्ञः अक्षरः एव च योगः योगः योगविदां नेता प्रधानपुरुषेश्वरः प्रधानपुरुषेश्वरः नारसिंहवपुः नारसिंहवपुः श्रीमान् श्रीमान् केशवः केशवः पुरुषोत्तमः पुरुषोत्तमः सर्वः सर्वः शर्वः शर्वः शिवः शिवः स्थाणुः स्थाणुः भूतादिः भूतादिः निधिरव्ययः निधिरव्ययः संभवः संभवः भावनः भावनः भर्ता भर्ता प्रभवः प्रभवः प्रभुः प्रभुः ईश्वरः ईश्वरः स्वयंभूः स्वयंभूः शंभुः शंभुः आदित्यः आदित्यः पुष्कराक्षः पुष्कराक्षः महास्वनः महास्वनः अनादिनिधनः अनादिनिधनः धाता धाता विधाता विधाता धातुरुत्तमः धातुरुत्तमः अप्रमेयः अप्रमेयः हृषीकेशः हृषीकेशः पद्मनाभः पद्मनाभः अमरप्रभुः अमरप्रभुः विश्वकर्मा विश्वकर्मा मनुः मनुः त्वष्टा त्वष्टा स्थविष्ठः स्थविष्ठः स्थविरो ध्रुवः स्थविरो ध्रुवः अग्राह्यः अग्राह्यः शाश्वतः शाश्वतः कृष्णः कृष्णः लोहिताक्षः लोहिताक्षः प्रतर्दनः प्रतर्दनः प्रभूतः प्रभूतः त्रिककुब्धाम त्रिककुब्धाम पवित्रं पवित्रं मङ्गलं परं मङ्गलं परम् ईशानः ईशानः प्राणदः प्राणदः प्राणः प्राणः ज्येष्ठः ज्येष्ठः श्रेष्ठः श्रेष्ठः प्रजापतिः प्रजापतिः हिरण्यगर्भः हिरण्यगर्भः भूगर्भः भूगर्भः माधवः माधवः मधुसूदनः मधुसूदनः ईश्वरः ईश्वरः विक्रमी विक्रमी धन्वी धन्वी मेधावी मेधावी विक्रमः विक्रमः क्रमः क्रमः अनुत्तमः अनुत्तमः दुराधर्षः दुराधर्षः कृतज्ञः कृतज्ञः कृतिः कृतिः आत्मवान् आत्मवान् सुरेशः सुरेशः शरणं शर्म शरणं शरणं शर्म शर्म। विश्वरेताः विश्वरेताः प्रजाभवः प्रजाभवः अहः अहः संवत्सरः संवत्सरः व्यालः व्यालः प्रत्ययः प्रत्ययः सर्वदर्शनः सर्वदर्शनः अजः अजः सर्वेश्वरः सर्वेश्वरः सिद्धः सिद्धः सिद्धिः सिद्धिः सर्वाधिः सर्वाधिः अच्युतः। सिद्धिः सिद्धिः सर्वाधिः सर्वाधिः अच्युतः अच्युतः वृषाकपिः वृषाकपिः अमेयात्मा अमेयात्मा सर्वयोगविनिसृतः सर्वयोगविनिसृतः वसुः वसुः वसुमनाः वसुमनाः सत्यः सत्यः समात्मा समात्मा असंमितः असंमितः समः समः अमोघः अमोघः पुण्डरीकाक्षः पुण्डरीकाक्षः वृषकर्मा वृषकर्मा वृषाकृतिः वृषाकृतिः रुद्रः रुद्रः बहुशिराः बहुशिराः बभ्रुः बभ्रुः विश्वयोनिः विश्वयोनिः शुचिस्रवाः शुचिस्रवाः अमृतः अमृतः शाश्वतस्थाणुः शाश्वतस्थाणुः परारोहः परारोहः महातपाः महातपाः सर्वगः सर्वगः सर्वविद्भानुः सर्वविद्भानुः विश्वक्सेनः विश्वक्सेनः जनार्दनः जनार्दनः वेदः वेदः वेदवित् वेदवित् अव्यङ्गः अव्यङ्गः वेदाङ्गः वेदाङ्गः वेदवित् वेदवित् कविः कविः लोकाध्यक्षः लोकाध्यक्षः सुराध्यक्षः सुराध्यक्षः धर्माध्यक्षः धर्माध्यक्षः कृताकृतः कृताकृतः चतुरात्मा चतुरात्मा चतुर्व्यूहः चतुर्व्यूहः चतुर्दंष्ट्रः चतुर्दंष्ट्रः चतुर्भुजः चतुर्भुजः भ्राजिष्णुः भ्राजिष्णुः भोजनं भोजनं भोक्ता भोक्ता सहिष्णुः सहिष्णुः जगदादिजः जगदादिजः अनघः अनघः विजयः विजयः जेता जेता विश्वयोनिः विश्वयोनिः पुनर्वसुः पुनर्वसुः उपेन्द्रः उपेन्द्रः वामनः वामनः प्रांशुः प्रांशुः अमोघः अमोघः शुचिः शुचिः ऊर्जितः ऊर्जितः अतीन्द्रः अतीन्द्रः संग्रहः संग्रहः सर्गः सर्गः धृतात्मा धृतात्मा नियमः नियमः यमः यमः वेद्यः वेद्यः वैद्यः वैद्यः सदायोगी सदायोगी वीरः वीरः माधवः माधवः मधुः मधुः अतीन्द्रियः अतीन्द्रियः महामायः महामायः महोत्साहः महोत्साहः महाबलः महाबलः महाबुद्धिः महाबुद्धिः महावीर्यः महावीर्यः महाशक्तिः महाशक्तिः महाद्युतिः महाद्युतिः। अनिर्देशवपुः अनिर्देशवपुः श्रीमान् श्रीमान् अमेयात्मा अमेयात्मा महाधृधृक् महाधृधृक्। महेश्वासः महेश्वासः महीभर्ता महीभर्ता श्रीनिवासः श्रीनिवासः सतांगतिः सतांगतिः अनिरुद्धः अनिरुद्धः सुरानन्दः सुरानन्दः गोविन्दः गोविन्दः गोविदां पतिः गोविदां पतिः। महेश्वासः महेश्वासः महीभर्ता मरीचिः मरीचिः दमनः दमनः हंसः हंसः सुपर्णः सुपर्णः भुजगोत्तमः भुजगोत्तमः हिरण्यनाभः हिरण्यनाभः सुतपाः सुतपाः पद्मनाभः पद्मनाभः प्रजापतिः प्रजापतिः। मृत्युः अमृत्युः सर्वदृक् सर्वदृक् सिंहः सिंहः संधाता संधाता संधिमान संधिमान स्थिरः स्थिरः अजः अजः दुर्मर्षणः दुर्मर्षणः शास्ता शास्ता विश्रुतात्मा विश्रुतात्मा सुरारिः सुरारिः। गुरुः गुरुः गुरुतमः गुरुतमः धाम धाम सत्यः सत्यः सत्यपराक्रमः सत्यपराक्रमः निमिषः निमिषः अनिमिषः अनिमिषः स्रग्वी स्रग्वी वाचस्पतिरुदरधीः वाचस्पतिरुदरधीः। अग्रणीः अग्रणीः ग्रामणीः ग्रामणीः श्रीमान् श्रीमान् न्यायः न्यायः नेता नेता समीरणः समीरणः सहस्रमूर्धा सहस्रमूर्धा विश्वात्मा विश्वात्मा सहस्राक्षः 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 सहस्रपात् सहस्रपात्। आवर्तनः आवर्तनः निवृत्तात्मा निवृत्तात्मा संवृतः संवृतः संप्रमर्दनः संप्रमर्दनः अहः संवर्तकः अहः संवर्तकः वह्निः वह्निः अनिलः अनिलः धरणीधरः धरणीधरः। सुप्रसादः सुप्रसादः प्रसन्नात्मा प्रसन्नात्मा विश्वधृक् विश्वधृक् विश्वभुक् विश्वभुक् विभुः विभुः सत्कर्ता सत्कर्ता सत्कृतः सत्कृतः साधुः साधुः जह्नुः जह्नुः नारायणः नारायणः नरः नरः। असंख्येयः असंख्येयः अप्रमेयात्मा अप्रमेयात्मा विशिष्टः विशिष्टः शिष्टकृत् शिष्टकृत् शुचिः शुचिः सिद्धार्थः सिद्धार्थः सिद्धसंकल्पः सिद्धसंकल्पः सिद्धिदः सिद्धिदः सिद्धिसाधनः सिद्धिसाधनः। वृषाही वृषाही वृषभः वृषभः विष्णुः विष्णुः वृषपर्वा वृषपर्वा वृषोदरः वृषोदरः वर्धनः वर्धनः वर्धमानः च विविक्तः विविक्तः श्रुतिसागरः श्रुतिसागरः। सुभुजः सुभुजः दुर्धरः दुर्धरः वाग्मी वाग्मी महेन्द्रः महेन्द्रः वसुदः वसुदः वसुः वसुः नैकरूपः नैकरूपः बृहद्रूपः बृहद्रूपः शिपिविष्टः शिपिविष्टः प्रकाशनः प्रकाशनः। ओजस्तेजोद्युतिधरः ओजस्तेजोद्युतिधरः प्रकाशात्मा प्रकाशात्मा प्रतापनः प्रतापनः वृद्धः वृद्धः स्पष्टाक्षरः स्पष्टाक्षरः मन्त्रः मन्त्रः चन्द्रांशुः चन्द्रांशुः भास्करद्युतिः भास्करद्युतिः। अमृतांशुद्भवः अमृतांशुद्भवः भानुः भानुः शशबिन्दुः शशबिन्दुः सुरेश्वरः सुरेश्वरः औषधम् औषधम् जगतः सेतुः जगतः सेतुः सत्यधर्मपराक्रमः सत्यधर्मपराक्रमः। भूतभव्य भवन्नाथः भूतभव्य भवन्नाथः पवनः पवनः पावनः पावनः अनलः अनलः कामः कामः कामकृत् कामकृत् कान्तः कान्तः कामः कामः कामप्रदः कामप्रदः प्रभुः प्रभुः। युगादिकृत् युगादिकृत् युगावर्तः युगावर्तः नैकमायः नैकमायः महासनः महासनः अदृश्यः अदृश्यः व्यक्तरूपः च सहस्रजित् सहस्रजित् अनन्तजित् अनन्तजित्। इष्टः इष्टः अविशिष्टः अविशिष्टः शिष्टेष्टः शिष्टेष्टः शिखण्डी शिखण्डी नहुषः नहुषः वृषः वृषः क्रोधः क्रोधः क्रोधकृत्कर्ता क्रोधकृत्कर्ता विश्वबाहुः विश्वबाहुः महीधरः महीधरः। अच्युतः अच्युतः प्रथितः प्रथितः प्राणः प्राणः प्राणदः प्राणदः वासवानुजः वासवानुजः अपानिधिः अपानिधिः अधिष्ठानम् अधिष्ठानम् अप्रमत्तः अप्रमत्तः प्रतिष्ठितः प्रतिष्ठितः। स्कन्दः स्कन्दः स्कन्दधरः स्कन्दधरः धुर्यः धुर्यः वरदः वरदः वायुवाहनः वायुवाहनः वासुदेवः वासुदेवः बृहद्भानुः बृहद्भानुः आदिदेवः आदिदेवः पुरन्दरः पुरन्दरः। अशोकः अशोकः तारणः तारणः तारः तारः शूरः शूरः शौरिः शौरिः जनेश्वरः जनेश्वरः अनुकूलः अनुकूलः शतावर्तः शतावर्तः पद्मी पद्मी पद्मनिभेक्षणः पद्मनिभेक्षणः। पद्मनाभः पद्मनाभः अरविन्दाक्षः अरविन्दाक्षः पद्मगर्भः पद्मगर्भः शरीरभृत् शरीरभृत् महर्धिः महर्धिः वृद्धः वृद्धः वृद्धात्मा वृद्धात्मा। महाक्षः महाक्षः गरुडध्वजः गरुडध्वजः। अतुलः अतुलः सरभः सरभः भीमः भीमः समयज्ञः समयज्ञः हविर्हरिः हविर्हरिः। सर्वलक्षणलक्षण्यः सर्वलक्षणलक्षण्यः लक्ष्मीवान् लक्ष्मीवान् समितिञ्जयः समितिञ्जयः। विक्षरः विक्षरः रोहितः रोहितः मार्गः मार्गः हेतुः हेतुः दामोदरः दामोदरः सखः सखः महीधरः महीधरः महाभागः महाभागः वेगवान् वेगवान् अमितासनः अमितासनः। उद्भवः उद्भवः क्षोभणः क्षोभणः देवः देवः श्रीगर्भः श्रीगर्भः परमेश्वरः परमेश्वरः। करणं करणं कारणं कारणं कर्ता कर्ता विकर्ता विकर्ता गहनः गहनः गुहः गुहः। व्यवसायः व्यवसायः व्यवस्थानः व्यवस्थानः संस्थानः संस्थानः स्थानदः स्थानदः ध्रुवः ध्रुवः परर्धिः परर्धिः परमस्पष्टः परमस्पष्टः तुष्टः तुष्टः पुष्टः पुष्टः शुभेक्षणः शुभेक्षणः। रामः रामः विरामः विरामः विरतः विरतः मार्गः मार्गः नेयः नेयः नयः नयः अनयः अनयः वीरः वीरः शक्तिमतां श्रेष्ठः शक्तिमतां श्रेष्ठः धर्मः धर्मः धर्मविदुत्तमः धर्मविदुत्तमः। वैकुण्ठः वैकुण्ठः पुरुषः पुरुषः प्राणः प्राणः प्राणदः प्राणदः प्रणवः प्रणवः पृथुः पृथुः हिरण्यगर्भः हिरण्य प्रणवः प्रणवः पृथुः पृथुः हिरण्यगर्भः हिरण्यगर्भः शत्रुघ्नः शत्रुघ्नः व्याप्तः व्याप्तः वायुः वायुः अधोक्षजः अधोक्षजः। ऋतुः ऋतुः सुदर्शनः सुदर्शनः कालः कालः परमेष्ठी परमेष्ठी परिग्रहः परिग्रहः उग्रः उग्रः संवत्सरः संवत्सरः दक्षः दक्षः विश्रामः विश्रामः विश्वदक्षिणः विश्वदक्षिणः। विस्तारः विस्तारः स्थावरस्थाणुः स्थावरस्थाणुः प्रमाणं प्रमाणं बीजमव्ययं बीजमव्ययम् अर्थः अर्थः अनर्थः अनर्थः महाकोशः महाकोशः महाभोगः महाभोगः महाधनः महाधनः। निर्विण्णः अनिर्विण्णः स्थविष्ठः स्थविष्ठः अभूः अभूः धर्मयूपः धर्मयूपः महामखः महामखः नक्षत्रनेमिः नक्षत्रनेमिः नक्षत्री नक्षत्री क्षमः क्षमः क्षामः। क्षामः समीहनः समीहनः। यज्ञः यज्ञः इज्यः इज्यः महेज्यश्च महेज्ञः च क्रतुः क्रतुः सत्रं सत्रं सतांगतिः सतांगतिः। सर्वदर्शी सर्वदर्शी विमुक्तात्मा विमुक्तात्मा सर्वज्ञः सर्वज्ञः ज्ञानमुत्तमम् ज्ञानमुत्तमम्। सुव्रतः सुव्रतः सुमुखः सुमुखः सूक्ष्मः सूक्ष्मः सुघोषः सुघोषः सुखदः सुखदः सुहृत् सुहृत् मनोहरः मनोहरः जितक्रोधः जितक्रोधः वीरबाहुः वीरबाहुः विदारणः विदारणः। स्वापनः स्वापनः स्ववशः स्ववशः व्यापी व्यापी नैकात्मा नैकात्मा नैककर्मकृत् नैककर्मकृत्। वत्सरः वत्सरः वत्सलः वत्सलः वत्सी वत्सी रत्नगर्भः रत्नगर्भः धनेश्वरः धनेश्वरः। धर्मगुप् धर्मगुप् धर्मकृत् धर्मकृत् धर्मी धर्मी सत् सत् असत् असत् क्षरं क्षरम् अक्षरम् अक्षरम् अविज्ञाता अविज्ञाता सहस्रांशुः सहस्रांशुः विधाता विधाता कृतलक्षणः कृतलक्षणः। गभस्तिनेमिः गभस्तिनेमिः सत्त्वस्थः सत्त्वस्थः सिंहः सिंहः भूतमहेश्वरः भूतमहेश्वरः आदिदेवः आदिदेवः महादेवः महादेवः देवेशः देवेशः देवभृद्गुरुः देवभृद्गुरुः। उत्तरः उत्तरः गोपतिः गोपतिः गोप्ता गोप्ता ज्ञानगम्यः ज्ञानगम्यः पुरातनः पुरातनः शरीरभूतभृत् शरीरभूतभृत् भोक्ता भोक्ता कपीन्द्रः कपीन्द्रः भूरिदक्षिणः भूरिदक्षिणः। सोमपः सोमपः अमृतपः अमृतपः सोमः सोमः पुरुजित् पुरुजित् पुरुषोत्तमः पुरुषोत्तमः विनयः विनयः जयः जयः सत्यसन्धः सत्यसन्धः दाशार्हः दाशार्हः सत्वतां पतिः सत्वतां पतिः। जीवः जीवः विनयिता साक्षी विनयिता साक्षी मुकुन्दः मुकुन्दः अमितविक्रमः अमितविक्रमः अम्भोनिधिः अम्भोनिधिः अनन्तात्मा अनन्तात्मा महोदधिशयः महोदधिशयः अन्तकः अन्त। अजः अजः महार्हः महार्हः स्वाभाव्यः स्वाभाव्यः जितामित्रः जितामित्रः प्रमोदनः प्रमोदनः आनन्दः आनन्दः नन्दनः नन्दनः नन्दः नन्दः सत्यधर्मा सत्यधर्मा त्रिविक्रमः त्रिविक्रमः। महर्षिः महर्षिः कपिलाचार्यः कपिलाचार्यः महर्षिः कपिलाचार्यः कृतज्ञः कृतज्ञः मेदिनीपतिः मेदिनीपतिः त्रिपदः त्रिपदः त्रिदशाध्यक्षः त्रिदशाध्यक्षः महाशृङ्गः महाशृङ्गः कृतान्तकृत् कृतान्तकृत् महावराहः महावराहः गोविन्दः गोविन्दः सुषेणः सुषेणः कनकाङ्गदी कनकाङ्गदी गुह्यः गुह्यः गभीरः गभीरः गहनः गहनः गुप्तः गुप्तः चक्रगदाधरः चक्रगदाधरः वेधाः वेधाः स्वाङ्गः स्वाङ्गः अजितः अजितः कृष्णः कृष्णः दृढः दृढः संकर्षणोच्युतः संकर्षणोच्युतः वरुणः वरुणः वारुणः वारुणः वृक्षः वृक्षः पुष्कराक्षः पुष्कराक्षः महामनाः महामनाः भगवान् भगवान् भगः भगः आनंदी आनंदी वनमाली वनमाली हलायुधः हलायुधः आदित्यः आदित्यः ज्योतिरादित्यः ज्योतिरादित्यः सहिष्णुः सहिष्णुः गतिसत्तमः गतिसत्तमः सुधन्वा सुधन्वा खण्डपरशुः खण्डपरशुः दारुणः दारुणः द्रविणप्रदः द्रविणप्रदः दिविस्पृक् दिविस्पृक् सर्वदृग्व्यासः सर्वदृग्व्यासः वाचस्पतिरयोनिजः वाचस्पतिरयोनिजः त्रिसामा त्रिसामा सामगः सामगः साम साम निर्वाणं निर्वाणं भेषजं भेषजं भिषक् भिषक् संन्यासकृत् संन्यासकृत् शमः शमः शान्तः शान्तः निष्ठा निष्ठा शान्तिः शान्तिः परायणं परायण शुभाङ्गः शुभाङ्गः शान्तिदः शान्तिदः स्रष्टा स्रष्टा कुमुदः कुमुदः कुवलेशयः कुवलेशयः गोहितः गोहितः गोपतिः गोपतिः गोप्ता गोप्ता वृषभाक्षः वृषभाक्षः वृषप्रियः वृषप्रियः अनिवर्ती अनिवर्ती निवृत्तात्मा निवृत्तात्मा संक्षेप्ता संक्षेप्ता क्षेमकृत् क्षेमकृत् शिवः शिवः श्रीवत्सवक्षाः श्रीवत्सवक्षाः श्रीवासः श्रीवासः श्रीपतिः श्रीपतिः श्रीमतां वरः श्रीमतां वरः श्रीधः श्रीधः श्रीशः श्रीशः श्रीनिवासः श्रीनिवासः श्रीनिधिः श्रीनिधिः श्रीविभावनः श्रीविभावनः श्रीधरः श्रीधरः श्रीकरः श्रीकरः श्रेयः श्रेयः श्रीमान् श्रीमान् लोकत्रयाश्रयः लोकत्रयाश्रयः स्वक्षः स्वक्षः स्वाङ्गः स्वाङ्गः सतानन्दः सतानन्दः नन्दिः नन्दिः ज्योतिर्गणेश्वरः ज्योतिर्गणेश्वरः विदितात्मा विजितात्मा अविधेयात्मा अविधेयात्मा। अव्ययात्मा सत्कीर्तिः सत्कीर्तिः छिन्न संशयः छिन्न संशयः। उदीर्णः उदीर्णः सर्वतश्चक्षुः सर्वतश्चक्षुः अनीशः अनीशः शाश्वतस्थिरः शाश्वतस्थिरः भूषयः भूषयः भूषणः भूषणः भूतिः भूतिः विशोकः विशोकः शोकनाशनः शोकनाशनः। अर्चिष्मान् अर्चिष्मान् अर्चितः अर्चितः कुम्भः कुम्भः विशुद्धात्मा विशुद्धात्मा विशोधनः विशोधनः अनिरुद्धः अनिरुद्धः अप्रतिरथः अप्रतिरथः प्रद्युम्नः प्रद्युम्नः अमितविक्रमः अमितविक्रमः। कालनेमिनिः कालनेमिनिः वीरः वीरः शौरिः शौरिः सूरजनेश्वरः सूरजनेश्वरः त्रिलोकात्मा त्रिलोकात्मा त्रिलोकेशः त्रिलोकेशः केशवः केशवः केशिः केशिः हरिः हरिः। कामदेवः कामदेवः कामपालः कामपालः कामी कामी कान्तः कान्तः कृतागमः कृतागमः अनिर्देश्यवपुः अनिर्देश्यवपुः विष्णुः विष्णुः वीरः वीरः अनन्तः अनन्तः धनञ्जयः धनञ्जयः। ब्रह्मण्यः ब्रह्मण्यः ब्रह्मकृत् ब्रह्मकृत् ब्रह्मा ब्रह्मा ब्रह्म ब्रह्म ब्रह्मविवर्धनः ब्रह्मविवर्धनः ब्रह्मवित् ब्रह्मवित् ब्राह्मणः ब्राह्मणः ब्रह्मी ब्रह्मी ब्रह्मज्ञः ब्रह्मज्ञः ब्राह्मणप्रियः ब्राह्मणप्रियः। महाक्रमः महाक्रमः महाकर्ता महाकर्ता महातेजाः महातेजाः महोरगः महोरगः महाक्रतुः महाक्रतुः महायज्वा महायज्वा महायज्ञः महायज्ञः महाहविः महाहविः। स्तव्यः स्तव्यः स्तवप्रियः स्तवप्रियः स्तोत्रं स्तोत्रं स्तुतिः स्तुतिः स्तोता स्तोता रणप्रियः रणप्रियः पूर्णः पूर्णः पूरयिता पूरयिता पुण्यः पुण्यः पुण्यकीर्तिः पुण्यकीर्तिः अनामयः अनामयः। मनोजवः मनोजवः तीर्थकरः तीर्थकरः वसुरेताः वसुरेताः वसुप्रदः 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 वासुदेवः वासुदेवः वसुः वसुः वसुमनाः वसुमनाः हविः हविः। सद्गतिः सद्गतिः सत्कृतिः सत्कृतिः सत्ता सत्ता सद्भूतिः सद्भूतिः सत्परायणः सत्परायणः शूरसेनः शूरसेनः यदुश्रेष्ठः यदुश्रेष्ठः सन्निवासः सन्निवासः सुयामुनः सुयामुनः। भूतावासः भूतावासः वासुदेवः वासुदेवः सर्वासु निलयः सर्वासु निलयः अनलः अनलः दर्पः दर्पः दर्पदः दर्पदः दृप्तः दृप्तः दुर्धरः दुर्धरः अपराजितः अपराजितः। विश्वमूर्तिः विश्वमूर्तिः महामूर्तिः महामूर्तिः दीप्तमूर्तिः दीप्तमूर्तिः अमूर्तिमान् अमूर्तिमान् अनेकमूर्तिः अनेकमूर्तिः अव्यक्तः अव्यक्तः शतमूर्तिः शतमूर्तिः शताननः शताननः। एकः एकः नैकः नैकः सवः सवः कः कः किं किं यत् यत् तत् तत् पदमनुत्तमं पदमनुत्तमं लोकबन्धुः लोकबन्धुः लोकनाथः लोकनाथः माधवः माधवः भक्तवत्सलः भक्तवत्सलः। सुवर्णवर्णः सुवर्णवर्णः हेमाङ्गः हेमाङ्गः वराङ्गः वराङ्गः चन्दनाङ्गदी चन्दनाङ्गदी वीरः वीरः विषमः विषमः शून्यः शून्यः घृताशीः घृताशीः अचलः अचलः चलः चलः। अमानी अमानी मानदः मानदः मान्यः मान्यः लोकस्वामी लोकस्वामी त्रिलोकदृक् त्रिलोकदृक् सुमेधाः सुमेधाः मेधजः मेधजः धन्यः धन्यः सत्यमेधाः सत्यमेधाः धराधरः धराधरः। तेजोवृषः तेजोवृषः द्युतिधरः द्युतिधरः सर्वशस्त्रभृतां वरः सर्वशस्त्रभृतां वरः प्रग्रहः प्रग्रहः निग्रहः निग्रहः व्यग्रः व्यग्रः नैकशृङ्गः नैकशृङ्गः गदाग्रजः गदाग्रजः। चतुर्मूर्तिः चतुर्मूर्तिः चतुर्बाहुः चतुर्बाहुः चतुर्व्यूहः चतुर्व्यूहः चतुर्गतिः चतुर्गतिः चतुरात्मा चतुरात्मा चतुर्भावः चतुर्भावः चतुर्वेदवित् चतुर्वेदवित् एकपात् एकपात्। समावर्तः समावर्तः अनिवृत्तात्मा अनिवृत्तात्मा दुर्जयः दुर्जयः दुरतिक्रमः दुरतिक्रमः दुर्लभः दुर्लभः दुर्गमः दुर्गमः दुर्गः दुर्गः दुरावासः दुरावासः दुरारिह दुरारिह। शुभाङ्गः शुभाङ्गः लोकसारङ्गः लोकसारङ्गः सुतन्तुः सुतन्तुः तन्तुवर्धनः तन्तुवर्धनः इन्द्रकर्मा इन्द्रकर्मा महाकर्मा महाकर्मा कृतकर्मा कृतकर्मा कृतागमः कृतागमः। उद्भवः उद्भवः सुन्दरः सुन्दरः सुन्दः सुन्दः रत्ननाभः रत्ननाभः सुलोचनः सुलोचनः अर्कः अर्कः वाजसनः वाजसनः शृङ्गी शृङ्गी जयन्तः जयन्तः सर्वविजयी सर्वविजयी। सुवर्णबिन्दुः सुवर्णबिन्दुः अक्षोभ्यः अक्षोभ्यः सर्ववागीश्वरेश्वरः सर्ववागीश्वरेश्वरः महाह्रदः महाह्रदः महागर्तः महागर्तः महाभूतः महाभूतः महानिधिः महानिधिः कुमुदः कुमुदः कुन्दरः कुन्दरः कुन्दः कुन्दः पर्जन्यः पर्जन्यः पावनः पावनः अनिलः अनिलः अमृताशः अमृताशः अमृतवपुः अमृतवपुः सर्वज्ञः सर्वज्ञः सर्वतोमुखः सर्वतोमुखः सुलभः सुलभः सुव्रतः सुव्रतः सिद्धः सिद्धः शत्रुजित् शत्रुजित् शत्रुतापनः शत्रुतापनः न्यग्रोधः न्यग्रोधः उदुम्बरः उदुम्बरः अश्वत्थः अश्वत्थः चाणूरान्ध्रनिषूदनः चाणूरान्ध्रनिषूदनः सहस्रार्चिः सहस्रार्चिः सप्तजिह्वः सप्तजिह्वः सप्तैधाः सप्तैधाः सप्तवाहनः सप्तवाहनः अमूर्तिः अमूर्तिः अनघः अनघः अचिन्त्यः अचिन्त्यः भयकृत् भयकृत् भयनाशनः भयनाशनः अणुः अणुः बृहत् बृहत् कृशः कृशः स्थूलः स्थूलः गुणभृत् गुणभृत् निर्गुणः निर्गुणः महान् महान् अधृतः अधृतः स्वधृतः स्वधृतः स्वास्यः स्वास्यः प्राग्वंशः प्राग्वंशः वंशवर्धनः वंशवर्धनः भारभृत् भारभृत् कथितः कथितः योगी योगी भृत् भारभृत् कथितः कथितः योगी योगी योगीशः योगीशः सर्वकामदः सर्वकामदः आश्रमः आश्रमः श्रमणः श्रमणः क्षामः क्षामः सुपर्णः सुपर्णः वायुवाहनः वायुवाहनः धनुर्धरः धनुर्धरः धनुर्वेदः धनुर्वेदः दण्डः दण्डः दमयिता दमयिता दमः दमः अपराजितः अपराजितः सर्वसहः सर्वसहः नियन्ता नियन्ता अनियमः अनियमः अयमः अयमः सत्त्ववान् सत्त्ववान् सात्विकः सात्विकः सत्यः सत्यः सत्यधर्मपरायणः सत्यधर्मपरायणः अभिप्रायः अभिप्रायः प्रियार्हः प्रियार्हः अर्हः अर्हः प्रियकृत् प्रियकृत् प्रीतिवर्धनः प्रीतिवर्धनः विहाय सगतिः ज्योतिः ज्योतिः सुरुचिः सुरुचिः हुतभुक् हुतभुक् विभुः विभुः रविः रविः विरोचनः विरोचनः सूर्यः सूर्यः सविता सविता रविलोचनः रविलोचनः। अनन्तः अनन्तः हुतभुक् हुतभुक् भोक्ता भोक्ता सुखदः सुखदः नैकजः नैकजः अग्रजः अग्रजः अनिर्विण्णः अनिर्विण्णः सदामर्षि सदामर्षि लोकाधिष्ठानं लोकाधिष्ठानम् अद्भुतः अद्भुतः सनात् सनात् सनातनतमः सनातनतमः कपिलः कपिलः कपिः कपिः अव्ययः अव्ययः स्वस्तिदः स्वस्तिदः स्वस्तिकृत् स्वस्तिकृत् स्वस्ति स्वस्ति स्वस्तिभुक् स्वस्तिभुक् स्वस्ति दक्षिणः स्वस्ति दक्षिणः अरौद्रः अरौद्रः कुण्डली कुण्डली चक्री चक्री विक्रमी विक्रमी ऊर्जितशासनः ऊर्जितशासनः शब्दादिगः शब्दादिगः शब्दसखः शब्दसखः शिशिरः शिशिरः सर्वरीकरः सर्वरीकरः अक्रूरः अक्रूरः पेशलः पेशलः लक्षः लक्षः दक्षिणः दक्षिणः क्षमिणां वरः क्षमिणां वरः विद्वत्तमः विद्वत्तमः वीतभयः वीतभयः पुण्यश्रवणकीर्तनः पुण्यश्रवणकीर्तनः उत्तारणः उत्तारणः दुष्कृतिः दुष्कृतिः पुण्यः पुण्यः दुःस्वप्ननाशनः दुःस्वप्ननाशनः वीरः वीरः रक्षणः रक्षणः सन्तः सन्तः जीवनः जीवनः पर्यवस्थितः पर्यवस्थितः अनन्तरूपः अनन्तरूपः अनन्तश्रीः अनन्तश्रीः जितमन्युः जितमन्युः भयापहः भयापहः चतुरस्रः चतुरस्रः गभीरात्मा गभीरात्मा विदिशः विदिशः व्यादिशः व्यादिशः दिशः दिशः अनादिः अनादिः भूर्भुवः भूर्भुवः लक्ष्मीः लक्ष्मीः सुवीरः सुवीरः रुचिराङ्गदः रुचिराङ्गदः जननः जननः जनजन्मादिः जनजन्मादिः भीमः भीमः भीमपराक्रमः भीमपराक्रमः आधारनिलयः आधारनिलयः अधाता अधाता पुष्पहासः पुष्पहासः प्रजागरः प्रजागरः ऊर्ध्वगः ऊर्ध्वगः सत्पथाचारः सत्पथाचारः प्राणदः प्राणदः प्रणवः प्रणवः पणः पणः प्राणं प्रमाणं प्राणनिलयः प्राणनिलयः प्राणभृत् प्राणभृत् प्राणजीवनः प्राणजीवनः तत्त्वं तत्त्वं तत्त्ववित् तत्त्ववित् एकात्मा एकात्मा जन्ममृत्युजरातिघः जन्ममृत्युजरातिघः भूर्भुवस्वस्तरुः भूर्भुवस्वस्तरुः तारः तारः सविता सविता प्रपितामहः प्रपितामहः यज्ञः यज्ञः यज्ञपतिः यज्ञपतिः यज्वा यज्वा। यज्ञाङ्गः यज्ञाङ्गः यज्ञवाहनः यज्ञवाहनः यज्ञभृत् यज्ञभृत् यज्ञकृत् यज्ञकृत् यज्ञी यज्ञी यज्ञभुक् यज्ञभुक् यज्ञसाधनः यज्ञसाधनः यज्ञान्तकृत् यज्ञान्तकृत् यज्ञगुह्यं यज्ञगुह्यम् अन्नम् अन्नम् अन्नादः एव च अन्नादः एव च आत्मयोनिः आत्मयोनिः स्वयं जातः वैकानः वैकानः सामगायनः सामगायनः देवकीनन्दनः देवकीनन्दनः सृष्टा सृष्टा क्षितीशः क्षितीशः आपनाशनः आपनाशनः शङ्खभृत् शङ्खभृत् नन्दकी नन्दकी चक्री चक्री शार्ङ्गधन्वा शार्ङ्गधन्वा गदाधरः गदाधरः रथाङ्गपाणिः रथाङ्गपाणिः अक्षोभ्यः अक्षोभ्यः सर्वप्रकरणायुधः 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 ॐ नमः इति सर्वप्रकरणायुधः ॐ नमः इति। श्रीराम राम राम इति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम नाम वरानने। श्रीराम राम राम इति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम नाम वरानने।